यह सर्वत्रानभिस्नेहस्तत्तत् प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यशस्विनः स्नेहिनः प्रज्ञापराः च प्रियाः वार्तावली वीक्षकाः कार्यक्रम विशेषस्य एतस्य नूतने अंके समेषामपि हार्दम् अभिनन्दनं करोमि। अहमस्मि गवीषद्विवेदी। अहं च नारायणदत्तमिश्रः अपि अभिवादये सकलान् वार्तावली दर्शकान्। दर्शकाः भवतां समेषां स्नेहाभिसेचनेन शुभकामनाभिः वा प्रवर्तमानः अस्ति प्रतिसप्ताहं वार्तावली प्रस्तुतिक्रमः। एतस्मिन्नेव क्रमे नूतनाङ्कस्वरूपस्य पुष्पस्य समर्पणक्रमे प्रस्तूयते हिन्द्याङ्ग्लभावानुवाद सहितम् एतदङ्कीयं सुभाषितम्। जिस व्यक्ति को प्रिय अप्रिय एक समान प्रतीत होते हों, सुख दुख एक समान लगते हों, यहाँ तक कि जिसे भूतकाल और भविष्यकाल ये दोनों भी एक समान प्रतीत होते हों, वह मनुष्य ही सबसे बड़ा धनी है। The one to whom likes and dislikes are the same, joy and sorrow are equal, and the past and future hold no distinction, that person is truly the richest of all. सुष्ठु भाषितम् दुःखेष्वनुद्विग्नमनः सुखेषु विगतस्पृहः भवति स्थितधीः इत्थमेव वर्णितमस्ति श्रीमद्भगवद्गीतायाम् अपि। आम वीतराग भयक्रोधः कश्चिदपि जनः स्थैर्यमाप्नोति अतः स्थैर्याय तु सर्वविध ज्ञानं भवति अपेक्षितम्। सर्वविध ज्ञानार्थं च देश विदेश गताः विविध घटनाः मनुजेन नूनं ज्ञातव्याः एव। अतएव वार्तावल्यां सुभाषितस्य अनन्तरम् उपकल्पितः भवति प्रवाहि वार्ताक्रमः। यत्र च सप्ताहावधौ घटिताः काश्चन प्रमुखाः चिताः घटनाः प्रवाहमय स्वरेण प्रस्तूयन्ते अवलोकयन्तु तावत्। प्रधानमंत्री नरेंद्र मोदी वाराणसी यात्रा क्रमे 22 कोट्यधिक रूप्यकाणां विभिन्नानां परियोजनानां कृतवान् शुभारम्भम्। प्रधानमंत्री कृषक योजनायाः 20 क्रमिकं देयराशिमपि प्रसारितवान् असौ। 10 कोटि कृषकाः जाताः लाभान्विताः। संसदः सदनयोः सिन्दूराभियान प्रसंगे अभवत् चर्चा। लोकसभायां प्रधानमन्त्रिणा उक्तं विश्वस्य कश्चिदपि नेता सिन्दूराभियानम् अवरोद्धुं नैव कथितवान्। सम्बोधनक्रमे सूत्रत्रयं प्रतिपादयन् प्रधानमन्त्री भारतीय सेनां प्रशस्तवान् अथ कांग्रेस दलं भृशं तर्जितवान्। अन्यानि महत्वपूर्ण विधेयकानि अपि सदनयोः चर्चार्थम् उपस्थापितानि जातानि। आगामी विधानसभा निर्वाचनात् पूर्वं बिहार राज्ये मतदातृपत्राणां विशिष्टं पुनरीक्षण कार्यं प्रवर्तमानम्। आयोगेन शुक्रवासरे प्रथमा संशोधिता मतदातृसूचिः अस्ति प्रकाशिता। एकमासं यावत् परिष्कार परामर्शादिकं प्रदातुम् अस्ति तत्रावसरः। अन्तिमा संशुद्धा च सूचिः सेप्टेम्बर मासस्य 30 दिनाङ्के प्रकाशयिष्यते। रक्षा मंत्री राजनाथ सिंह 84तमे नागरिक सेवा दिवसावसरे आयोजिते कार्यक्रमे संबोधनं कृतवान्। सिन्दूराभियान प्रसंगे असौ कथितवान् यत् एतस्मिन् अवधौ रक्षा मन्त्रालयस्य सर्वैः अपि विभागैः समन्वय पुरस्सरम् उत्कृष्टं कार्यं साधितम् इति। आर्थिक दृशा विशिष्टा कीर्तिः भारतेन अस्ति आप्ता। जुलाई मासे वस्तु सेवा कर संग्रहः प्रायः 2 लाख कोटि रूप्यकात्मकः जातः। विगत वर्षापेक्षया संकलने जाता प्रतिशतं 7.5 परिमिता वृद्धिः। 71तम राष्ट्रीय चलचित्र पुरस्काराणाम् उद्घोषणं सञ्जातम्। उत्कृष्टाभिनेत्रीरूपेण पुरस्कारं संयुक्तरूपेण शाहरुख खान इत्यसौ अथ विक्रांत मेसी इत्यसौ च प्राप्तवन्तौ। रानी मुखर्जी इत्यसौ च मिसेस् चटर्जी वर्सेस् नॉर्वे इत्येतस्मै चलचित्राय उत्कृष्टाभिनेत्र्याः पुरस्कारं समार्जयत्। रशिया देशस्य सुदूर पूर्ववर्ती क्षेत्रे कमचटका इत्याख्ये प्रायद्वीपे 8.8 मितः अधिकतीव्रतायुतः भूकम्पः जातः। प्रशान्त महासागरस्य केषुचित् भागेषु एतेन 16 फीट् परिमितः सामुद्रिकतरङ्गः दृष्टिङ्गतः आसीत्। प्रसङ्गेऽस्मिन् अधिकजनधनहानिपरा सूचना तावत् नास्ति आप्ता।
मध्य प्रदेशस्य विधानसभायां मन्त्रि विधायकयोः संस्कृतभाषिकः प्रश्नोत्तरक्रमः जनसञ्चारमाध्यमेषु प्रसृतः जायमानः। विधायकस्य अभिलाष पाण्डेयस्य संस्कृतभाषा सम्बद्धानां प्रश्नानाम् उत्तराणि विद्यालयीय शिक्षा मन्त्री उदय प्रताप सिंहः संस्कृतभाषया एव प्रदत्तवान्। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालये डॉक्टर केशव बलीराम हेडगेवारान्ताराष्ट्रिय शैक्षणिक भवनस्य उद्घाटनं संघप्रमुखेण मोहन भागवत वर्येण अथ महाराष्ट्र मुख्यमन्त्रिणा कृतम्। एतस्मिन् अवसरे संघप्रमुखः उक्तवान् यत् भारतस्य वास्तविकम् अभिज्ञानं संस्कृतेन भवितुम् अर्हति। केन्द्रीय खेल मंत्री मनसुख मांडवियाः फिडे महिला विश्वचषक विजेत्र्याः दिव्या देशमुख इत्येतस्याः सम्माननम् अकरोत्। विश्वचषकस्य सह विजेत्री कोनेरु हम्पी अपि अध्यन्तर्जालं कार्यक्रमे समुपस्थिता जाता। दिव्या देशमुखः कार्यक्रमे अवदत् यत् सा प्रतियोगितया विशिष्टं शिक्षणम् आप्नोत्। प्रवाहिवार्तानाम् अनन्तरं कार्यक्रमवर्तिनी केन्द्रज प्रभागे समयः अस्ति वृत्तप्रस्तुतेः। वृत्तं च अस्ति एतस्मिन् पर्याये प्राचीन मन्दिराद्धृतम्। दर्शकाः जानन्त्येव भवन्तः यत् भारते संस्कृतेः मन्दिराणां च माहात्म्यम् अनिर्वचनीयमिति। एतादृशानां रिक्थानां संरक्षणप्रयासाः अनारतं जायमानाः सन्ति। नूनमेव तत्रापि संस्कृत तमिल वाङ्मयाश्रित संस्कृत्याधृतस्य गङ्गैकोण्ड चोलपुरम् इति मन्दिर विशेषस्य च विषये संकल्पितमस्ति इह ख्यापनम्। आयान्तु अवलोकयामः वृत्तविशेषम्। तमिलनाडु राज्यस्य अरियलूर जनपद सम्बद्धे जयनकोण्डम क्षेत्रे स्थितमस्ति ऐतिहासिकं सांस्कृतिकं च विशिष्टरिक्तभूतं गङ्गैकोण्डचोलपुरं मन्दिरम्। यदीयनामान्तरणं गङ्गैकोण्डचोलीश्वर मन्दिरम् इत्यपि आप्यते। चोलनरेशेन राजेन्द्र चोल प्रथमेन सहस्रवर्षपूर्वम् उत्कृष्ट स्थापत्य कला निरूपकं संस्कृत तमिल इतिहास समुद्बोधकं समग्रतः भारतीय संस्कृति समुत्थापकं हि एतद् मन्दिरं भगवते शिवाय ससमर्पणमासीत् स्थापितम्। वस्तुतः गंगां नदीं यावत् चोल शक्ति संवलित साम्राज्यस्य संप्रसारात् परं राजेन्द्र चोल प्रथमेन गंगा क्षेत्र विजेतृ रूपम् उपाधिं गृहीत्वा गङ्गैकोण्डचोलपुरम् इत्येतत् स्थलं राजधानीत्वेन अपि आसीत् ख्यापितम्। मन्दिरम् एतत् तञ्जावूरस्थ बृहदीश्वर मन्दिर शैलीं स्मारयति, यत्र परिष्कृतायाः शिल्पकलायाः वैशिष्ट्यं प्रतिकणम् अनुभवितुं शक्यते। मंदिर भित्तिषु उत्कीर्णैः शिलालेखादिभिः तात्कालिक चोल शासकानाम् उपलब्धयः, धार्मिक मान्यताः, प्राशासनिक व्यवस्थाः च सहजतया प्रकटिताः भवन्ति। सहैव इह सम्मुखम् आयान्ति वेद पुराण काव्य शास्त्र सम्पृक्तानि संस्कृतानि अथा तमिल भाषाश्रितानि अपि तथ्यानि। वस्तुतः एतन्मन्दिरगतं शिलालेखादिकं समेत्य अत्र उत्कीर्णानि पौराणिक चित्रादीनि अपि नूनं संस्कृत तमिल भाषयोः युगपद माहात्म्यं समक्षम् उपस्थापयन्ति, येन भारतीय संस्कृतिगतम् अभिन्नम् ऐक्यं सम्प्रकाशितं भवति। यूनेस्को इत्येतया संस्थया एतस्य ऐतिहासिकस्य अत्यन्त विशिष्टस्य मन्दिरस्य माहात्म्यम् अभिलक्ष्य गङ्गैकोण्डचोलपुरम् इति मन्दिरम् अत एव विश्वरिक्तस्थलत्वेन ख्यापितपूर्वम्। तावत् सद्यः एव चोलशासकानाम् उपलब्धिजातगतं सहस्राब्दीकं माहात्म्यम् अथ भारतीय संस्कृतेः अद्वितीयता सम्प्रकाशनोद्देश्यमाधृत्य प्रधानमन्त्रिणः नरेन्द्र मोदिनः विशेषोपस्थितिः अपि गङ्गैकोण्डचोलपुरम् इत्याख्यस्य दिव्यस्य मन्दिरस्य भव्यताम् ऐतिहासिकतां च द्विगुणितां विहितवती। प्रधानमन्त्रिणः तत्र प्रवासपर पूजनादिकार्यैः नूनं गङ्गैकोण्डचोलपुरम् इत्येतस्य मन्दिरस्य ऐतिहासिकी, सांस्कृतिकी, जागतिकी च महत्ता पुनरपि सर्वसमक्षं सम्प्रकाशिता। राजेंद्र चोल ने गंगैकोंड चोलपुरम कोविल की स्थापना भी की थी। यह मंदिर
आज भी विश्व का एक आर्किटेक्चरल वंडर है। चोला राजाओं के ये कार्य, उनसे जुड़े ये आयोजन, ये एक भारत श्रेष्ठ भारत के महायज्ञ को नई ऊर्जा, नई शक्ति और नई गति देते हैं। निश्चयेन गंगैकोण्डचोलपुरम् इत्येतद्धि मन्दिरं चोलशासकानां कालादेव धर्मभाषा संस्कृतीनां दृष्ट्या भारतीय समृद्धेतिहासस्य जीवत् साक्षाद्वा प्रतीकभूतं सत् भारतं भारतीय रिक्थजातं च इतोपि गौरवान्वितं कुर्वत् सततं शोभते शोभेत च। नारायण दत्त मिश्र विहितं वार्तावली वृत्तं डीडी न्यूज़। रम्यम ऐतिहासिकं च श्री शंकर सदनम श्रावण मासे च भारतीय ज्ञान परंपरा पोषके मंदिर विशेषे आधृतस्य वृत्तस्य अवलोकनं भवद्भ्यः अपि रोचेत। कथं नहीं, शिवः तु अस्ति सर्वप्रियः सर्वरुचिकरः। अस्तु, सम्प्रति कार्यक्रम प्रस्तुतिक्रमे अग्रे सरामः त्रिज्या प्रभागं प्रति। त्रिज्या प्रभागान्तर्वर्तिनी संवादक्रमे अतिथिः अस्ति अद्य प्रसिद्धः राजनेता। यह संस्कृत भाषी अस्ति इत्येतदस्ति अतिथेः वैशिष्ट्यम्। कः अस्ति असौ परंपरा संपोषकः राष्ट्राय समर्पित जीवनः अतिथि विशेषः। किं च अस्ति संस्कृत विषयकं तदीयं चिन्तनम् अवलोकयामः। अहं प्रतापचंद्र षडंगी लोकसभायाः सदस्यत्वेन निर्वाचितः। अहं संस्कृतेन वक्तुमिच्छामि, अनुमति मिलिष्यति वा? संस्कृत अस्माकं राष्ट्रस्य प्राणः भवति। संस्कृतं विना भारतस्य कल्पनामपि असम्भवं। मानवीय मूल्यबोधानां भण्डारः भवति अस्माकं संस्कृत साहित्यम्। साधारण जीवन समुन्नत विचार संपन्नः सामान्य स्थलात् संसद यावत् सदैव संस्कृताय संस्कृतोत्कर्षाय च सेवाव्रती संस्कृत समुपासकः विचक्षणः हि अस्ति लोकसभायाः प्रसिद्धः सांसदः प्रतापचन्द्रः षडंगी। यस्य सकलमपि जीवनं संस्कृतेन अस्ति ओतप्रोतम्। संस्कृत विषये प्रतापचन्द्र षडंगी वर्यः किं विशिष्टं चिन्तयति इति जानीमः वार्तावल्याः एतस्मिन् अभिनवे साक्षात्कारक्रमे। नमस्कारः महोदय। नमस्कार। वार्तावली कार्यक्रमस्य विशिष्टे संवादक्रमे एतस्मिन् भवतः हार्दिकं स्वागतं करोमि। महोदय, संस्कृतज्ञः सांसदः भवान्, संस्कृतेन संसदः भवान् सम्भाषणमपि करोति। एतस्मिन् विषये किं चिन्तयति? नहीं, अहं वास्तवे संस्कृतज्ञः न अस्मि। संस्कृतं प्रति मम मनसि श्रद्धा अस्ति। अहं स्वचेष्टया यदा कुत्रापि संस्कृतकार्यक्रमे गच्छामि संस्कृतेन वक्तुं प्रयासं करोमि। संसदे अपि अहं संस्कृतेन वदामि। संस्कृतं मम श्रद्धाया विषय भवति। अहं वास्तवतया संस्कृतमातुः सेवकः इति चिन्तयामि। वास्तवतः संस्कृतभाषा एक अन्तः प्रेरणायुक्ता भाषा। संस्कृतभाषा एक कृत्रिम भाषा न भवति, एक प्राकृतिकभाषा, स्वयंभू भाषा। यतः भगवान् श्रीकृष्णेन श्रीमद्भगवद्गीताया उक्तं यद् यदा चरति सृष्टं तत्तद्देवेतरो जनः स यत् प्रमाणं कुरुते लोकास्तदनु वर्तते। संस्कृत एक देवभाषा, गीर्वाणवाणी, अमृत भाषा। यदा कदापि अवसरं मिलति अहं संस्कृतेन वक्तुं प्रयासं करोमि। तद् दृष्ट्वा जनाः चिन्तयन्ति सम्भवतः कि प्रताप षडंगी संस्कृत उपाधि न प्राप्तवान्, परन्तु प्रयासं कर्ता संस्कृतेन वक्तुं पारयति। तर्हि वयं सर्वे किमर्थं न पारयामः? अत्यंत उत्कृष्ट रूपेण, उत्कृष्टतर रूपेण अहं संस्कृतं, वयं सर्वे संस्कृतं वक्तुं पारयामः। आत्मविश्वासस्य वर्धनं भवति। महोदय, तत्र संसदि भाषान्तरकार्यं, सांसदानां भाषणानां तत्र वक्तव्यानां भाषान्तरकार्यमपि प्रचलति। तत्र संस्कृति अपि, संस्कृतस्य अपि भाषान्तरकार्यं संस्कृतभाषायाम् अपि भवति। एतस्मिन् विषये मया एतदपि श्रुतं यत् भाषान्तरकार्याणाम्, अनुवादकार्याणां तत्र प्रकाशनमपि शीघ्रमेव भविष्यति। एतस्मिन् विषये भवान् किं चिन्तयति? कः विचारः भवतः? तत्तु अतीव उचितं। यथा समस्तभाषाणां प्रकाशनं भवति तर्हि संस्कृतभाषाणाम् अपि प्रकाशनं भवतु।
तन्माध्यमेन जनाः अपि समीचीनरूपेण ज्ञातुं पारयन्ति किं किं संस्कृतेन सांसदाः वदन्ति ते अपि ज्ञातुं पारयन्ति। महोदय, मम अग्रिमः प्रश्नः अस्ति यत् शिक्षानीतौ राष्ट्रियशिक्षानीतौ तत्र भारतीयज्ञानपरम्परायाः पाठ्यक्रमः तत्र प्रचलति, युवानः पठन्ति, छात्राः पठन्ति, एतस्य कथं प्रभावं पश्यति भवान् भविष्ये? अवश्यं प्रभावः अत्यन्त प्रेरणादायकः भविष्यति। माननीय नरेंद्र मोदी महोदयेन शिक्षानीतौ अत्यन्त प्रेरणादायक परिवर्तनं कृतवन्तः। अस्माकं ज्ञानपरम्परा अत्यन्त प्राचीना, अतीतस्य घनान्धकारवेदने इतिहासतः दूरं दन्तकथया तीक्ष्णधारमपि असमर्थ तस्मिन् समये अस्माकं देशे एक चमत्कार सभ्यता संपन्न सुसंस्कृत राष्ट्रजीवनस्य प्रारम्भः अभवत्। अस्माकं ऋषयः सगर्वेण कथितवन्तः क्रयन्तो विश्वमार्यम्, अर्थात् समग्र विश्वे वयं ज्ञानालोक वितरणं करिष्यामः, वयं तेषां स्पर्धितोत्तरदायात्। तस्मिन् समये अपि कला, साहित्य, विज्ञान, दर्शन, गणित, खगोल विद्या, ज्योतिर्विद्या, चिकित्सा विद्या, वास्तुशास्त्र, युद्ध विद्या, अर्थशास्त्र, राजनीतिशास्त्र, अध्यात्मशास्त्र, समग्र ज्ञान विज्ञानस्य भण्डार अस्माकं संस्कृत वाङ्मये स्थितम् आसीत्, अद्यापि अस्ति। इदानीमपि समग्र विश्वस्य ज्ञानकेन्द्रः भवति भारतः। वास्तविकतया समग्र विश्वस्य श्रद्धा इदानीं भारतं प्रति समाकृष्टा भवति, तद्भवति अस्माकं संस्कृत साहित्य कारणतः। संस्कृत साहित्ये किं वा न आसीत्, विज्ञानम् अस्ति, दर्शनम् अस्ति, सर्वमेव अस्ति। अतः अस्माकं ज्ञान परंपरा एक होलिस्टिक एजुकेशन, सामग्रिक शिक्षा प्रदानार्थं प्रेरणा ददाति। अस्माकम् उपनिषदे एक चमत्कार उपाख्यानम् अस्ति। एक अत्यन्त तेजस्वी ब्रह्मचारी गुरुदेवानां कृते कथितवन्तः, कस्मिन् भगवो विज्ञाते सर्वमिदं विज्ञातं भवति इति। What is that by knowing which we can know the whole universe? Is there any common principle? गुरुदेव अत्यंत चमत्कार तात्पर्यपूर्ण उत्तरं प्रददाति। स कथयति द्वे विद्ये वेदितव्ये इतिहासम् अपरा अपराश्च। सत्यं। द्वे विद्ये इति अपरा विद्या, ऑर्डिनरी साइंस, इतिहास, भूगोल, दर्शन सर्वमेव अपरा विद्या। वेदाः अपि अपरा विद्या ऋषयः कथयन्ति साहसपूर्वकम्। तर्हि परा विद्या किम्? अतः परा तया यत् अक्षरम् अधिगम्यते ऋषयः कथयन्ति, वो अनंत ईश्वरस्य प्रत्यक्ष ज्ञानं कारयति, तद्भवति परा विद्या, श्रेष्ठ विद्या। तत् अस्माकं समग्र उपनिषद साहित्ये ईदृशी आत्मज्ञानं पूर्णमस्ति। अर्थात् केवल आध्यात्मिक उन्नति न कथितवन्तः, भौतिक उन्नति उभयविधं। सत्यं। तत् सामग्रिक शिक्षा अस्माकं ज्ञानपरम्परा। अस्तु महोदय, तर्हि विकसित भारतस्य संकल्पना अस्ति, तत्र संस्कृतस्य कथं स्थानं पश्यति भवान्? यदा राष्ट्रियशिक्षानीतौ अपि भारतस्य ग्रन्थानां तत्र अध्ययनाध्यापनं प्रचलति। महाभारते एक उपाख्यानम् अस्ति। कदाचित् पितामह भीष्म महोदयानां कृते एक प्रश्नम् आगच्छति, विकसित राष्ट्रस्य लक्षणं किम्? स कदापि स्विमिंग पूल, रास्ता, मार्ग इत्यादि न कथितवान्। स कथयति, यदा घनान्धकारे, रात्रस्य घनान्धकारे एक सुंदरी तरुणी दिव्याभरणभूषिता, दिव्यालंकार विमंडिता भूत्वा ग्राम, नगर, पहाड़, पर्वत, अरण्य सर्वत्र निर्विघ्नेन विचरणं कर्तुं पारयति, तद्भवति विकसित राष्ट्रस्य लक्षणं। कथं? अस्य राष्ट्रस्य चरित्र, व्यक्ति चरित्र अत्यंत समुन्नत भवति, अन्यथा ईदृशी संभावना नास्ति। अस्माकं परंपरायां, शिक्षायां चरित्र गठनोपरि सर्वाधिक गुरुत्वम् अस्ति। मनु महाराजेन सहस्र वर्षात् पूर्वम् उक्तवान्, एतद् देश प्रसूतस्य सकाशात् अग्रजन्मनः सों स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवः। अस्माकं संस्कृत वाङ्मये समग्र मूल्यबोधानां भण्डारम् अस्ति। मातृभक्ति, पितृभक्ति, गुरुभक्ति, देशभक्ति, गौभक्ति, समाजनिष्ठा, जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। अतः संस्कृत वाङ्मय विषये संस्कृत ज्ञानं भविष्यति। ईदृशी मूल्यबोधानां प्रयोग माध्यमेन युवावर्गाणां चरित्र निर्माणं भविष्यति। यस्मिन् राष्ट्रस्य चरित्र, युवावर्गाणां चरित्र उन्नतं भविष्यति, तस्मिन् राष्ट्रस्य भविष्यतमपि समुज्ज्वलं भविष्यति। शिक्षायाः उद्देश्यं किं? सा विद्याया विमुक्तये। अस्माकं वेदाः कथयन्ति, विद्या द्वारा मनुष्य दरिद्रतातः मुक्ति प्राप्स्यति, अज्ञानतातः मुक्ति प्राप्स्यति, दुर्बलतातः मुक्ति प्राप्स्यति, अपूर्णतातः मुक्ति प्राप्स्यति, पुनः जन्म मरण चक्रतः अपि मुक्ति प्राप्स्यति। अतः राष्ट्रजीवने
समुन्नत भविष्यति किन्तु राष्ट्र भवति व्यक्तीनां समाहार यदि व्यक्तिजीवन समुन्नत भविष्यति ज्ञान विज्ञानस्य प्रभावेन तर्हि राष्ट्रभक्त चरित्रवान् अन्यायस्य प्रतिकार कर्तुं समर्थ ईदृशी बलविक्रमभरा युवा वर्गाणां माध्यमेन राष्ट्रजीवन अपि परिवर्तनं भविष्यति रूपान्तरणं भविष्यति। सत्यं महोदय। एकवाक्येन किं भारतं किं संस्कृतम् इति यदि भवान् वक्तुम् इच्छति युवभ्यः तर्हि अत्र किं प्रकाशयिष्यति भवान्? भारतीय संस्कृति संस्कृताश्रयी भगवान व्यासदेवेन इति पूर्वं गुरु परंपरा क्रमेण श्रुत्वा लक्ष वेद श्लोका वेद मंत्रः अस्माकं पूर्वजः मनसि धारितवन्तः। कालक्रमेण जनानां स्मृतिशक्ति ह्रासकारणतः वेदज्ञानं विलुप्तं भविष्यति इति विचिन्त्य व्यासेन तेषां संकलनं कृतवन्तः देवनागरी लिपि माध्यमेन। पुनः वेदानाम् आपातविरोधी मतवादानां सामञ्जस्य विधाय ते एक अद्भुत तर्कपूर्ण शास्त्रं रचितवन्तः यद् भवति व्याससूत्र अथवा ब्रह्मसूत्र अथवा शारीरिक सूत्र अथवा वेदांत सूत्र। पुनः अष्टादश पुराणानि रचितवन्तः। पुनः श्रीमद्भागवत अद्वितीय भक्ति ग्रंथ रचितवन्तः। श्रीमद्महाभारत लक्ष्य श्लोकात्मक समस्त विद्यानां भंडार ते रचितवन्तः। तन्मध्ये दीपस्तंभ स्वरूप दर्शन शास्त्र शिरोमणि श्रीमद्भगवद्गीता अपि संयोजितवन्तः। पंचदशी भवतु विवेक चूड़ामणि भवतु समस्त शास्त्र संस्कृतेन युक्तं। किं सर्वाणि शस्त्राणि परित्यज्य वयं भारतस्य कल्पना कर्तुं पारयामः वा? नहि। जनाः कथितवन्तः विना रामायणं गीतां विना कविं कालिदासं भारतं भारतमनेः। अतः संस्कृतं त्यक्त्वा भारतस्य कल्पना कर्तुमेव। परन्तु युवानः जानन्तु यत् संस्कृते सकलविधमपि शास्त्रं तत्र ते सर्वमपि ज्ञातुं शक्नुवन्ति इति तस्मिन् विषये। अस्तु महोदय, तर्हि संस्कृतं विना भारतं नैव। भारतस्य ज्ञानार्थं गौरवान्वितं ते युवानः भवन्तु, भविष्यमपि गौरवान्वितं स्यात् संस्कृतं पठित्वा संस्कृतम् अधीत्य। वार्तावली कार्यक्रमाय भवता समयः प्रदत्तः, धन्यवादः। नमस्कारः। सुसंस्कृतं संवादमाकर्ण्य नूनं भवन्तः दर्शकाः अपि प्रेरिताः स्युः। सम्प्रेरणेन सह सम्प्रति समेभ्यः मनोरञ्जनपरं संस्कृतमयं सङ्गीतमपि प्रस्तोतव्यं ननु। निश्चयेन एषः प्रभागः तु सर्वेभ्यः अत्यन्तं प्रियः अस्ति। ससङ्गीतं संस्कृतभाषाश्रितं समाराधनं कस्मै न रोचेत। अत एव संस्कृतसङ्गीतनिर्झरी क्रमे तावत् शिवाराधनमेव अत्र उपस्थाप्यते। संस्कृत स्वरः हृदयम् आह्लादयति, मनश्च झङ्कृतं करोति। वार्तावली क्रमः अपि एषः समेषां संस्कृतमनांसि झङ्कृतानि कुर्यात्। अथ भवतां समेषां स्नेहभाग् भवतु संस्कृतकार्यक्रमः एषः सर्वदा। दर्शकाः स्वप्रतिक्रियाः प्रेषणार्थं भवन्तः सविनयं निवेद्यन्ते। अत्र प्रदर्श्यमानेषु सङ्केतस्थलेषु स्वीयाभिप्रायान् अथ संस्कृतदिवसमालक्ष्य स्वीयपरामर्शान् अवश्यं प्रेषयन्तु। प्रतिस्पन्दन प्रतीक्षारताः वयं सम्प्रति अनुज्ञापनीयाः भवद्भिः अग्रिमाङ्क प्रस्तुत्यर्थम्। नमोस्तु तावत् युगपत् संस्कृतविज्ञेभ्यः संस्कृतानुरागिभ्यः च। भैरव
रुद्राय महारुद्राय कालरुद्राय कल्पान्तरुद्राय वीररुद्राय रुद्ररुद्राय घोररुद्राय अघोररुद्राय वार्ताण्डरुद्राय अंडरुद्राय ब्रह्माण्डरुद्राय चण्डरुद्राय प्रचण्डरुद्राय दण्डरुद्राय सूररुद्राय वीररुद्राय भवरुद्राय भीमरुद्राय अदलरुद्राय विदलरुद्राय सुदलरुद्राय महादलरुद्राय धलादलरुद्राय तलादलरुद्राय पाद